नमः आद्यायै सिनोवत्स प्रवक्ष्यामि अद्दास्तोत्रं महाफलं यः पठेत् सततं भक्त्या स एव विष्णुवल्लभः मृत्युव्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि दौमासौ बन्धनात् मुक्तिः विप्रवक्त्रात् सुतं यदि मृतवत्सा जीववत्सा सन्मासं श्रवणं यदि नौकायां संकटे युद्धे पठनाज्जयमाप्नुयात् लिखित्वा स्थापयेत् गेहे नाग्निचौरभयं काचित् राजस्थाने जये नित्यं प्रसन्नाः सर्वदेवता ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला इन्द्रा